कणकधारास्तोतम् अङ्गं हरेः पुलकभूषणमाशयन्ती भूङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृताखीलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवताया मुक्ता मुहुर्विदधती वदने मुरारे रेमत्र पाप्रणिहितानि गतागतानि मालादृशोर्मधुकरीवमोहोत्पलेया सा मे श्रियं दिशतु सागरसम्भवायाः विश्वामरेन्द्रपदविभ्रमदानदक्षम् आनन्दहेतुरधिकं मुरविद्विषोऽपि ईशन्निषिदतु मयि क्षणमीक्षणार्धम् रोदर सहोदरमिन्दिरायाः आ मिलिताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितकणिमेकपक्षमणेत्रम् ूते भवेन्मम भुजङ्गशयनाङ्गनायाः वावन्तरे मधुजिताशितकौस्तु भेया हारावलीव हरणीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयाः कालाम्बुदालिललितरोषिकैटभारे धाराधरे स्फुरति या तटिदङ्गनेव मातुः समस्तजगतामहणीयमूर्तिं भद्राणि मे दिशतु भार्गवनन्दनायाः पदं प्रथमता किल यत्प्रभावा माङ्गल्यभाजिमधुमातिनिमण्मथेन मय्यापतेतदीयमन्थरमिक्षणार्धम् मन्दालसं च मकरालयकण्यकायाः दत्यादयानुपवनो द्रविणाम्बुधारा अस्मिन् किञ्चन विहङ्गशिशो विषण्णे दुष्कर्मधर्ममपनीयचिरायु दूरम् नारायणप्रणयिनी नयनाम्बुवाहा इष्टाविशिष्टमतयोऽपि ययादयार्द्र दृष्ट्या त्रिविष्टपपदं सुलभं लभन्ते दृष्टिप्रहष्टकमलोदरदीप्तिरिष्टाम् पुष्टिं कुशिष्टमम पुष्करविष्टरायाः गिर्देवति गरुडाध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभीति सृष्टिस्थितयप्रलेकेषु संस्थितायै तस्यै नमोऽस्त्रिभुवने कगुरुस्तरुण्ये श्रुते नमोऽस्तु शुभकर्मफलप्रसूते रक्ते नमोऽस्तु रमणीयगुणार्णवायै शक्ते नमोऽस्तु पुष्टे नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालीकनिभाननाय नमोऽस्तु दुग्धो दधिजन्मभूते नमोऽस्तु सोमामृतसोदराय नमोऽस्तु नारायणवल्लभायै नमोऽस्तु हेमाम्बुजपीठिकायै नमोऽस्तु भूमण्डलनायिकायै नमोऽस्तु देवादिदयापरायै नमोऽस्तु शाङ्गां युधवल्लभायै नमोस्तु देवे भृगुनन्दनायै नमोस्तु विष्णोरुरसिस्थितायै नमोस्तु लक्ष्मे कमलाललायै नमोऽस्तु दामोदरवल्लभायै नमोस्तु, दामो नमोस्तु कान्ते कमलेक्षणायै नमोस्तु भूते भुवनप्रसूते नमोस्तु देवादिविरर्चितायै नमोस्तु नन्दात्मजवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानविभवानि सरोरुहाक्षि तद्वदनानि दुरिताहरणोदतानि मामेव मातर्णीशङ्कलयुन्तमान्ये यत्कटाक्षसमुपासनाविधिः सेवकस्य सकलार्थसम्पदाः सन्तनोति वचनाङ्गमानसे स्वामुरारि हृदयेश्वरि भजे सरसिजनिलये सरोजहस्ते धवलतमां शुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभुतिकरिप्रसीदमह्यम् दिक्तास्तिभिः कनकुम्भमुखावसृष्टं स्वरवाहिनी विमलचारुजलुप्ताङ्गीं प्रार्थनामामि मामि जगतामजननीमशेष लोकाधिनाथ गृहिणीम् अमृताब्धिपुत्रीम् कमले कमलाक्षवल्लभे त्वं करुणापुरतरङ्गीतैरपाङ्गे अवलोकाय माम किञ्चना प्रथमपात्रमकृत्रिमदयाया स्तुवन्त ये स्तुतिभीरमुभीरनहुं त्रयीमयि त्रिभुणमातरं विताशयाः सुवर्णधारास्तोत्रं यच्छङ्कराचार्यनिर्मितं त्रिसन्नयपठेत् नित्यं स समो भवेत् इति शङ्कराचार्यकृतं श्रीकणकधारास्तोत्रं सम्पूर्णम्